नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। पञ्चविंशति षड्विंशत्यधिक द्विसहस्रतम अध्ययनवर्षे वैद्यकीयविभागे 50 800 षट्सहस्र छात्ररिक्तदाः सन्तीति देशीयवैद्यकीय कमीशन संघः NMC संघः अवदत्। इत्थं भारतराष्ट्रे वैद्यकीय छात्ररिक्तदा संख्याः 7,323,000 एकलक्षमिति रूपे वर्धयति स्म। सहस्रजनेषु एकः भिषग्वरः इति लोकारोग्यसङ्घस्य मार्गदण्डनिर्णयपश्चात्तले भाविनि पञ्चवर्षाभ्यन्तरे 75,000 नववैद्यकीय स्नातकोत्तरीय छात्ररिक्तता अपि अनुवदनीयम्। कैरल्यां कासर्गोड वयनाड वैद्यकीय कलाशालासु 50 छात्ररिक्तता च अङ्गीकृता अस्ति। भौमतापोर्जस्य साहाय्ये वैद्युतिनिर्माणे भारतराष्ट्रं सज्जीकरोति। एतदर्थं केन्द्र पुनरुपयोगमन्त्रालयः देशीयनयं च प्रख्यापयति स्म। जोशीमठ प्रभृति उत्तराखण्ड राज्यस्य पुनः 16 राज्येषु च ईदृशभौमसौरयन्त्रागारम् उचितमिति ददर्श। राज्येषु तेलङ्गाना राज्यं प्रथमपरिगणनाविषये आगच्छति। भौमवधः तीक्ष्ण उष्णाद् उत्पादयन्तीम् ऊर्जमेव भौमतापोर्जम् अथवा जियोथर्मल एनर्जी इति ज्ञायते। भौमतापात् वैद्युतिनिर्माणकेन्द्राणि जियोथर्मल स्टेशन इति नाम्ना ज्ञायते। एतेभ्यः पद्धतिभ्यः 10 गिगावाट् वैद्युतिं जनयितुं शक्यते। बाष्पात् निर्माति इत्यतः इन्धनव्ययं नास्ति च। धन्यवादः।